गुजराते संस्कृत विकासाय गुजरात सर्वकारस्य गुजरात राज्य संस्कृत बोर्ड द्वारा संस्कृत सप्ताह आयोजनं कृतम् अस्ति। एषा सप्ताहस्य संस्कृत सप्ताहस्य विशेष आयोजनम् अस्ति। यथा त्रीणि दिनानि आयोजनम् अस्ति। संस्कृत गौरव यात्रा, संस्कृत संभाषण दिनं, संस्कृत साहित्य दिनं। संस्कृत गौरव यात्रा, ऐसा यात्रा न केवलम उत्सव किंतु अस्मदीय संस्कृत भाषायां महत्वस्य प्रतीकः। अस्माकं संस्कृतं केवलं भाषा नास्ति, अपि तु अस्माकं संस्कृति अस्ति। गौरव यात्रायां वयं लोकानां मध्ये संस्कृत भाषायाः महत्वस्य प्रचारयामः। आगच्छन्तु सर्वे।